जय श्री कृष्ण। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्वस्था सविस्तस्तविरो ध्रुवः अग्राय शाश्वत कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्य समात्मा संमितः समः अमोघ पुंडरीकाक्ष काक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृत शाश्वत स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्युः चतुर्दंष्टश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुर् अमोघ शुचिरुर्चितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृदुः महेश्वासो महीभर्ता श्रीनिवासं सतां गतिः अनिरुद्धसुरानन्दो गोविंदो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भोजगोत्तमः हिरण्यनाभः पद्मनाभ प्रजापतिः अमृत्युः सर्वदुःखं संधाता सन्धिमान् स्थिरः अजो दुर्मरषणस्तास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्भि वाचस्पतिरुदारधीः अग्रणीरग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अहः संवत्सरो संवत्सर संवत्सरो वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहत्सूपश्
क्षिपिविष्टप्रकाशनः ओजस्तेजो धृतिधर प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राण प्राणदो वासवानुजः अपाननिधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणसार शूरशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत् महर्तिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्तः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभणं देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परर्धि परमस्पष्ट पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणद प्रणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो धर्मयूपो महामुखः नक्षत्रनेमिर्नक्षत्री चमः सामः समीहनः यज्ञ इज्जो महेश्च प्रतृं सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भोदनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृत्भोक्ता कपीन्द्रो भुरिदक्षिणः सोमको मृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयत्सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदयशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदत्रिदशादक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः
वेदात् स्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर् दारुणोद्रविणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निगः श्रीसामासामगसाम निर्वाणं भेषजं विशत् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदस्पृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्विरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः ऐकोनैकः सवक्खं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रमृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजुषनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महारुधो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः
शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरो श्वस्थश्चाणुरान्द्रनिषूदनः सहस्रार्जित् सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणगुणनिर्गुणो महान् अधृतस्वधृतश्वास्य प्राङ्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः श्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता तमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायप्रियर्होः प्रियकृत्प्रीतिवर्धनः विहाय स गतिश्चोति सुरुचिर्हुतभुक् विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनंत भोक्ता सुखदो नैकजो ग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतन्तम कपिलः कपिरव्ययः स्वस्तिदत् स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमोचित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणांवरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दृशकृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणसन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्री जितमन्युर्भयापहः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादिपूर्वो लक्ष्मी सुवीरो रुचिरांगदः जननो जन्म जन्मादि भीमो भीम पराक्रमः नादारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगस्तत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानस्सामगायनः देवकीनन्दन सृष्टा क्षितीशपापनाशनः शङ्खवृन्नन्दकी चक्री शारङ्गन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नमः जय श्री शङ्खवृन्नन्दकी चक्री शारङ्गन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः। जय श्री कृष्ण। जय श्री कृष्ण दादा, जय श्री कृष्ण। ओम सुरू करू। जाते जय श्री कृष्ण। ओम विश्वपूर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतादिर्निधिरव्ययः शम्भो भावनो भर्ता प्रभुः प्रभुरेश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः अग्रः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिकुब्धाम पवित्रं मङ्गलं परम्।
ईशान्य प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशं शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजो सर्वेश्वर सिद्धि सिद्धि सर्वादिरुच्यता वृषा कपिरमेयात्मा सर्वयोगविनश्रुतः वसुर्वसुमनः सत्य समात्मा समितिः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो घोषिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृत शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृता चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिशः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनप्राशुर् अमोघ शुचिरुचितः अतीन्द्र सर्व सर्वो दुतात्मा नियमो यमः वेदो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामाहो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दर्शवपु श्रीमान् अमेयात्मा महातिदृक् महेश्वासो महेश्वर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःखसिंहः सन्नाटा सन्धिमान् स्थिरः अजो दुर्मशनः शास्त्रा विश्रुताता सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्पर्धी वाचस्पतिरुदारधीः अग्रनिर्गामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रसाक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त संप्रवर्धनः अह संवर्तको वह्निरनिलो धरणिधरः सुप्रसाद प्रसन्नात्मा विश्वभुक् विभु सत्कर्ता सत्कृति साधुर्जन्मुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकुच्छुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः ऋषा ऋषभो विष्णु ऋषपर्वा ऋषा हि ऋषभो विष्णुर्ऋषपर्वा ऋषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा वृतापनः रुद्रस्वष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करो द्युतिः अमृताशुद्भवो भानुशशिबिन्दुः सुरेश्वरः औषधैः जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्यभुवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट श्रीखण्डी नवशो ऋषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासनानुजः अपान्नितिरनिष्ठानः अप्रमत्य प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तानरस्तानः शूरिशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मपद्मिनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्वशरीरभृत् महीधुरुद्धात्मा महोक्षो गरुडध्वजः अतुलशरभो भीमो समयज्ञो हविर्हर्य सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गृहः व्यवसायो व्यवस्थानः संस्थानस्थानदो गृहः परमत्पष्टतुष्टपुष्टक्षुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयाः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणः प्राणदः प्रवणकृतो हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थानरस्थानं प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः
पुनर्विन्यस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्रि क्षमः समीहणः यज्ञो युज्यो महेश्यज्यो कर्तृत्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुलभ सुव्रत सुमुख सुष्म सुघोष सुखद सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारिणः स्वावनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सि रत्नगर्भोदनेश्वरः धर्मकृद्धर्मी सदसक्षमक्षरम् अविदाता सहस्राशुर्विदहता कृतलक्षणः गवस्तनेमि सत्त्वस्तं सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यो पुरातनः शरीरभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको व्रतपः सोमो पुरुजित् पुरुसप्तमः विनयो जय सत्यसङ्गो दाशाः सात्वतां पति जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्बो निधरनन्तात्मा मोदतिशयोऽन्तकः अजो महारस्वाभाव्यो जितामित्रप्रबोधनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराह गोविन्दः सुषेणकनकागदी मुर्योगविरोगहर गुप्तचक्रगदाधरा वेदा सांगोजितः कृष्णो दृढः सङ्घर्षणच्युतः वरुणो वारुणो रुक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वाखण्ड परशुर् दारुणो द्रविणप्रदः दिवि सर्वदुर्व्यासो वाचस्पतिरयोनिजः त्रिसामासामगस्साम निर्वाणं भेजनं विशक् सन्न्यासपुच्छं शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुमलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तो निवृत्तात्मा संक्षिप्ताक्षे मुकुच्छिव श्रीवत्सवक्षा श्रीनिवास श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रय श्रेयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सकीर्तिचिह्न संशयः विद उद्दीर्ण सर्वदिचक्षुर् अनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान्नर्चितः कुम्भो विशुदाता विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमी निहावीर शौर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेव कामपालः कान्तकुतागमः अनिर्दर्शव पुरविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मणो ब्रह्मकृद् ब्रह्म विवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्राह्मणो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव्यप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूर्यता पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्दुरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैको सवक्तः किं यद तदपदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो धृता शलचलचल अमानी मानदो मान्य लोकः स्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो ऋषो दुतिधर प्रकाशात् तेजो ऋषो दुतिधर सर्वशस्त्रभूताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकुशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्वेदवेकपात् समावर्तो निवृत्तात्मा ताई परत घ्या ताई समावर्तो ताई परत घ्या अ? हा श्लोक परत घ्या चुकतंय अच्छा समावर्तो निवृत्तात्मा चतुर्मूर्तीश घ्या ताई चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात्
समावर्तो निवृत्तात्मा दुर्जयो दुरितविक्रमः सीमाताई तुमचा आवाज येत नाहीये. सीमाताई ताई तुमचा आवाज येत नाहीये. सीमाताई बघतो मी, 1 मिनिट थांबतो, नाही तर मग पुढल्यांना देतो. काय करावं? स्वप्नाताई त्या काही येत नाहीयेत परत. बहुतेक त्यांचा नेट गेलाय. बर, मग काय करू? तेच मलाही बोलू का? कळत नाहीये. यांनाच मृणालताईंनी ऍड्रेस केलाय, त्यांनाच देऊ का मग म्हणायला? थोडे श्लोक चालेल. राहिलेत आणि वेळही थोडा आहे अगदी. मग मी म्हणू का पटकन? बर त्यांच्या घ्या नंतर घ्या होईल ना. म्हण. बर ठीक आहे, घ्या तुम्ही. समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्तु लोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापणः अग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्धनिषोदनः सहस्रार्ची सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिरणघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमक्षमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोर्ह प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुद्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतबुद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिरः कपिरप्ययः स्वस्ति स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलिश्चक्री विक्रम्युर्जित शासनः शब्दातिगः शब्दसः शिशिरश्चर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीर्जितमन्युर्बापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास्य प्रजाग्रह ऊर्ध्वगः सत्पथाचार प्राणद प्रणवप्पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः
यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृक् यज्ञकृद् यज्ञि यज्ञभृक् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्त्वयै जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खवृन्नन्दकी चक्री क्षारं धन्वा गदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्नन्दकी चक्री क्षारं धन्वा गदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमैति।